दशकम् 6 एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षच्छचक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशवगणास्तव केशपाशाः उल्लासचिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रै निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाच्च दशनाशमनच्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणामुकरन्ध्रमग्निः देवाभुजस्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनसुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा कुक्षे समुद्रनिवहा वसनन्तु सन्ध्ये सेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नकास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहो चारूरुयुग्मचरणं करुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यसरित्समुदयस्तरवच्चरो मा जियादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः स तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्दिरोगान् नारायण अखिलगुरो भगवन्नमस्ते।